गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनररुपुरुषादात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्धभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन् यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा वचति बदजनः श्रोत्रदैव स्फुटेयम्। येधे धावद्वयं तु स्थिरतरमनसा विश्वपीडा बहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तस्वच्चद्वात्यदच्चादितपरसुखचित् गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्भे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्ता बलिसुभगदमे निर्मल ब्रह्मसिन्धौ। कल्लोलोल्लासतुल्यं खलु विमलधरं स्वत्वमाहुस्तदात्मा कस्मान्तो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्या देनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पातिकाले। तस्याः संसुप्तमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा तदासी स्वमहिमविभवा कुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यक्रदाराधरललितकलायावळी केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं। लक्ष्मीनिस्सङ्गलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्जः सञ्चिन्तकानां वपुरनुकलये मारुदागारणाद। कष्टादे सृष्टिश्रेष्ठा बहुधर भवके दावका जीवबाजाम् इत्येवं पूर्वमाले चितमजितमया नैव मत्याभिजाने। नोसे जीवा कथं वा मधुरधरमितं त्वत्वबुश्चित्रसाद्रं नेत्रैः श्रोत्रैश्च भीत्वा परमरससुधां बोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनप्यत्थितानपि अत्तान् कामानजस्रं वितरति परमानन्द सान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधि कपलः पारिजातो हरे त्वं शूत्रं तं सक्रवाटी त्रिममभिलषति व्यक्तमर्ति व्रजोऽयम्। कारुण्यात् काममन्यं तदति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्याधीशदेन्ये जगति परजने स्वात्मनोऽभीश्वरस्त्वं। त्वय्युच्चैरारमन्ति प्रतिपतमधुरे चेदनास्पीतभाग्याः
त्वंशात्मा रामये वेति अदुलगुणगण तारसौरे नमस्ते ऐश्वर्यं शङ्कारदीश्वरविनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहै शोभगीतम् अङ्गासङ्गा सदा श्रीः अखिलविदसिन वाभिते सङ्गवार्ता तत्त्वादाघारवासिन् मुरहर भगवत् सप्तमुख्याश्रयोऽसि गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।